दशकं 33 अम्बरीषचरित्रं मोक्षाब्धिराहं वैवस्वदाख्यमनुपुत्र नभागजात वैवस्वदाख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्रसुतोऽम्बरीषो नाभागनामक नरेन्द्रसुतोऽम्बरीषो सप्तार्णवावृतमघि दयितोऽपि रेमे सप्तार्णवावृतमघि दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव वैवस्वदाख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्रसुतोऽम्बरीषो सप्तार्णवावृतमघि दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृतः प्रसादं भक्त्यैव देव न चिरादभृतः प्रसादं येनास्य याचनमृतेऽप्यभिरक्षणार्थं येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारं चक्रं भवान् प्रविततारसहस्रधारं त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृतः प्रसादं येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं सद्वादशी व्रतमतो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं सद्वादशी व्रतमतो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं तत्रातपार्णदिने भवतर्चनान्ते तत्रातपार्णदिने भवतर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च सनृपेण परार्तिशीलो भोक्तुं वृतश्च सनृपेण परार्तिशीलो मन्दं जगाम यमुनां नियमान् विदास्यन् मन्दं जगाम यमुनां नियमान् विदास्यन् तत्रातपार्णदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च सनृपेण परार्तिशीलो मन्दं जगाम यमुनां नियमान् विदास्यन् राज्ञातपारणमुहूर्तसमाप्तिकेधात् राज्ञातपारणमुहूर्तसमाप्तिकेधात् वारैव पारणमकारि भवत्परेण वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्य दृशाभिजानन् प्राप्तो मुनिस्तदत दिव्य दृशाभिजानन् क्षिप्यन् कृदोद्धृतजटो विततानकृत्यां क्षिप्यन् कृदोद्धृतजटो विततानकृत्यां राज्ञातपारणमुहूर्तसमाप्तिकेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्य दृशाभिजानन् क्षिप्यन् कृदोद्धृतजटो विततानकृत्याम् कृत्यां च ताम् असिधरां भुवनं दहन्तीं कृत्यां च ताम् असिधरां भुवनं दहन्तीं अग्रे विवीक्ष्य नृपतिर्न पदाच्च कम्पे अग्रे विवीक्ष्य
नृपतिर्न पदाच्च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनं ते त्वद्भक्तपादमभिवीक्ष्य सुदर्शनं ते कृत्यानलं सलभयन्मुनिमन्वदावीत् कृत्यानलं सलभयन्मुनिमन्वदावीत् कृत्यां च ताम् असिधरां भुवनं दहन्तीम् अग्रे विवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनं ते कृत्यानलं सलभयन्मुनिमन्वदावीत् धावन्नशेषभुवनेषु बियास पश्यन् धावन्नशेषभुवनेषु बियास पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः कः कालचक्रमतिलङ्घयतीत्यपास्तः सर्वं ययौ च स भवन्तमवन्तयैव सर्वं ययौ स च भवन्तमवन्ततैव धावन्नशेषभुवनेषु बियास पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः सर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिं नमन्तं भूयो भवन्निलयमेत्य मुनिं नमन्तं प्रोचे भवान् अहमृषे ननु भक्तदासः प्रोचे भवान् अहमृषे ननु भक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यम् ज्ञानं तपश्च विनयान्वितमेव मान्यन् याह्यम्बरीशपदमेव भजेति भूमन् याह्यम्बरीशपदमेव भजेति भूमन् भूयो भवन् निलयमेत्य मुनिं नमन्तं प्रोचे भवान् अहमृषे ननु भक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादो तावत् समेत्य मुनिना स गृहीतपादो राजापसृत्य भवदस्त्रम् असावनौषीत् राजापसृत्य भवदस्त्रम् असावनौषीत् चक्रे गते मुनिरदात् अखिलाशिषोऽस्मै चक्रे गते मुनिरदात् अखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् तावत् समेत्य मुनिना स गृहीतपादो राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदात् अखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमाम् अनाश्वान् राजा प्रतीक्ष्य मुनिमेकसमाम् अनाश्वान् सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नं सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः सायुज्यमाप च समां पवनेशपायाः राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः श्रीहरये नमः।